वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणे विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः न गुरोरधिकं ज्ञानं तस्मै श्री गुरवे नमः। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। सुभाषितरसास्वादः सज्जनैः सह संगतिः सेवा विवेकी भूपस्य दुःखनिर्मूलनं। यथा देशस्तथा भाषा यथा राजा तथा प्रजा यथा भूमिस्तथा तोयं यथा बीजं तथाङ्कुरः। पक्षिणां बलमाकाशं बालानां रोदनं बलं दुर्बलस्य बलं राजा मत्स्यानामुदकं बलम्। नक्षत्रभूषणश्चन्द्रो नारीणां भूषणं पतिः पृथिवीभूषणं राजा विद्या सर्वस्य भूषणम्। अहिंसा परमो धर्मः तथा हिंसा परो दमः। अहिंसा परमं दानम् अहिंसा परमं तपः। आरोग्यं परमो लाभः सन्तोषः परमं धनम्। विश्वासः परमं मित्रं राष्ट्रसेवा परं सुखम्।